सरस्वती नृत्यतु वाचि मे सदा। सुप्रभातं, स्वागतं, शुभस्वागतं सर्वेभ्यः छात्रेभ्यः। षष्ठकक्षायाः पञ्चमः पाठः वृक्षाः इति। एषा कविता वर्तते। प्रथमं कवितां पठामः। वने वने निवसन्तो वृक्षा, वनं वनं रचयन्ति वृक्षा। शाकादोलासीना विहगाः तैः किमपि कूजन्ति वृक्षा। पिबन्ति पवनं जलं सन्ततं साधुजना इव सर्वे वृक्षा। स्पृशन्ति पादैः पातालं च नभः शिरस्सु वहन्ति वृक्षा। पयोदर्पणे स्वप्रतिबिम्बं कौतुकेन पश्यन्ति वृक्षा। प्रसार्य स्वच्छाया संस्तरणं कुर्वन्ति सत्कारं वृक्षा। एवम् अस्माभिः वृक्षाः इति कविता अधीता वर्तते. We have by hearted and thoroughly studied the poem Vriksha. And we started in the previous class the Abhyasa, where we have learnt Napumsakalinga Prathama Vibhakti Ekavachanam, Dvivachanam, Bahuvachanam, and Pullinga Dvitiya Vibhakti Ekavachanam, Dvivachanam, Bahuvachanam. And today we will learn कोष्टकेषु प्रदत्तशब्देषु उपयुक्तविभक्तिं योजयित्वा रिक्तस्थानानि पूरयताम्. अर्थात यदा कर्तृपदं, कर्मपदं, क्रियापदम् इति त्रीणि पदानि वाक्ये मुख्यानि भवन्ति. In a sentence, three words are very important. That is subject, object, and verb. The structure of the sentence in Sanskrit is first subject will come, then object, finally verb. Whereas in structure of sentence in English is subject, verb, object. Is it? So अत्र पश्यामः. उदाहरणं पश्यन्तु. अहं रोटिकां खादामि. रोटिका आकारान्त स्त्रीलिङ्गे अस्ति, तस्मात् द्वितीया विभक्ति रोटिकाम् इति भवति. इदानीं वाक्यानि पश्यामः, तेषाम् अभ्यासं सम्पादयामः. त्वं डैश पिबसि. जल, जलशब्दः नपुंसकलिङ्गे अस्ति. जलं, जले, जलानि. त्वं जलं पिबसि. किं लेखनीयं? जलम्. छात्रः डैश पश्यति. दूरदर्शन, दूरदर्शन शब्दः अस्ति नपुंसकलिङ्गे. फलं, फले, फलानि. दूरदर्शनं, दूरदर्शने, दूरदर्शनानि. तस्य द्वितीया विभक्ति एकवचनं. दूरदर्शनं, दूरदर्शने, दूरदर्शनानि, दूरदर्शनम् इति भवति. छात्रः दूरदर्शनं पश्यति. तृतीयं वाक्यं वृक्षाः डैश पिबन्ति. पवनशब्दः अकारान्त पुल्लिङ्गे अस्ति. पवनः, पवनौ, पवनान्. पवनः, पवनौ, पवनाः. पवनं, पवनौ, पवनान् इति द्वितीया विभक्तिः. तस्मात् द्वितीया विभक्ति एकवचने पवनम् इति भवति. वृक्षाः पवनं पिबन्ति. वृक्षाः पवनं पिबन्ति. ताः डैश लिखन्ति. अत्र पश्यन्तु, कथा इति अस्ति. कथा रोटिका इतिवत् आकारान्त स्त्रीलिङ्गशब्दः अस्ति. कथा, कथे, कथाः, कथाम् इति द्वितीया विभक्ति एकवचनं. ताः कथां लिखन्ति. ताः कथां लिखन्ति. आवां डैश गच्छावः. अत्रापि जन्तुशाला आकारान्त स्त्रीलिङ्गशब्दः अस्ति. जन्तुशाला, जन्तुशाले, जन्तुशालाः, जन्तुशालाम् इति द्वितीया विभक्ति एकवचनम्. एवम् आवां जन्तुशालां गच्छावः. जन्तुशाला मीन्स जू.
ओके, पुनः एकवारं पश्यामः. अहं रोटिकां खादामि. I eat rotis. त्वं जलं पिबसि. You drink water. छात्रः दूरदर्शनं पश्यति. Student sees the television. वृक्षाः पवनं पिबन्ति. Trees drink the air, take the air. ताः कथां लिखन्ति. Those ladies are writing stories. आवां जन्तुशालां गच्छावः. Both of we go to zoo. Aham means I alone. Avam means both of we together. Vayam means all of we. Is it clear? Jalam, दूरदर्शनं, पवनं, कथां, जन्तुशालाम् इति भवति. अग्रे पश्यामः. तृतीयः अभ्यासः. अधोलिखितेषु वाक्येषु कर्तृपदानि चिनुताम्. कर्तृपदं कर्ता नाम कः. कर्तुरित् कर्ता स्वतन्त्रः कर्ता. क्रियान्वयितुं कर्तृत्वम् अर्थात् क्रियया सम्बद्धः यः भवति सः कर्ता भवति. अवगतं? यथा शिशुः क्षीरं पिबति, तत्र कर्ता शिशुः. अजः तृणं चरति, अजः. अवगतं? वानरः वृक्षम् आरोहति, वानरः कर्ता भवति. एवम् अत्र पश्यामः कर्तृपदं किं. कर्ता मीन्स् सब्जेक्ट. You have to identify the subject in the sentences. Understood? What is the subject? Subject is the word which is always related to the kriya pada, that is the verb. Let us see. Vrikshaha nabhaha shirassu vahanti. Atra कर्तृपदं वृक्षाः. विहगाः वृक्षेषु कूजन्ति. Vihagaha, birds chirp in the trees. So that is who is chirping? It is the Vihagaha, birds. Payodarpane vrikshaha swapratibimbam pashyanti. Trees see their images in the mirror of water. Who are seeing? That is the trees. That's why vrikshaha iti kartrupadam. And never get this misconception. The first word is not always karta. Karta is the one who is doing and who is related to the verb. Krushakaha annani utpadayati. Farmers produce the food. Who is producing? Farmer. That's why krushakaha iti. Utpadayati. Kaha utpadayati? Krushakaha utpadayati. सरोवरे मत्स्याः सन्ति. Fishes are there in the pond. Who is living? That is fish. That's why मत्स्याः मीनाः. अवगतं? वृक्षाः नभः शिरस्सु वहन्ति. कर्तृपदं वृक्षाः. विहगाः वृक्षेषु कूजन्ति. कर्तृपदं विहगाः. पयोदर्पणे वृक्षाः स्वप्रतिबिम्बं पश्यन्ति. वृक्षाः कर्तृपदम्. कृषकः अन्नानि उत्पादयति. कृषकः कर्तृपदम्. सरोवरे मत्स्याः सन्ति. कर्तृपदं मत्स्याः इति भवति. चतुर्थः अभ्यासः. प्रश्नानाम् उत्तराणि एकपदेन लिखत. You have to write the answers in single word. What is that single word? You have to find out. Vrikshaha kaihi patalam sprushanti. Trees touch the underground by what? That is padaihi. Padaihi. Uttaram likanto padaihi. By with their legs they touch the underground. Padaihi. They have many roots. Roots are called as legs here. Vrikshaha padaihi patalam sprushanti. Eka padam. You have to write only single word, that is
पादैः. नेक्स्ट क्वेश्चन. वृक्षाः किं रचयन्ति? वृक्षाः किं रचयन्ति? उत्तरं वनम्. उत्तरं वनम्. तृतीयः प्रश्नः. तृतीयः प्रश्नः. विहगाः कुत्र आसीनाः? विहगाः कुत्र आसीनाः? Where are the birds sitting? उत्तरं शाकादोला. शाकादोला. विहगाः शाकादोलायाम् आसीनाः. शाकादोला इति लिखन्तु. अन्तिमः प्रश्नः. कौतुकेन वृक्षाः किं पश्यन्ति? Curiously, what do the trees see? किं पश्यन्ति? उत्तरं स्वप्रतिबिम्बम्. उत्तरं स्वप्रतिबिम्बम्. पुनरेकवारं प्रश्नान् पठित्वा उत्तरं वदामि. वृक्षाः कैः पातालं स्पृशन्ति? उत्तरं पादैः. द्वितीयः प्रश्नः. वृक्षाः किं रचयन्ति? उत्तरं वनम्. उत्तरं वनम्. तृतीयः प्रश्नः. विहगाः कुत्र आसीनाः? विहगाः कुत्र आसीनाः? उत्तरं शाकादोला. शाकादोलायाम्. अन्तिमः प्रश्नः. कौतुकेन वृक्षाः किं पश्यन्ति? कौतुकेन वृक्षाः किं पश्यन्ति? उत्तरं स्वप्रतिबिम्बम्. स्वप्रतिबिम्बम् इति उत्तरं भवति. धन्यवादाः. भवतु शुभदिनं. भवतु अनुदिनम्. अग्रिमकक्षायाम् अनन्तराभ्यासं पठामः.